निरंजन येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं तस्मै वाक्यकारं वरदं मुनित्रयं विभुर्विजयतेतराम्। इदानीं कृदन्तकृत्यप्रकरणे सुप्रभातं महोदय। सुप्रभातं स्वामी। वञ्चेर्गतौ इति सूत्रेण वयम् अद्यतनवर्गम् आरभामहे। वञ्चेः गतौ इति अस्ति सूत्रम्। वञ्चेर्गतौ इति सूत्रं दृश्यते अत्र। तत्र एवमस्ति द्विपदं सूत्रं। वञ्चेः गतौ इति द्विपदं सूत्रमस्ति एतत्। वञ्चेः इति षष्ठी एकवचनं। वञ्च धातु अस्ति। वञ्च धातु वञ्चुगतौ इति धातु अस्ति। वञ्च धातोः वञ्चगतार्थक गत इत्यर्थे नानार्थवः धातवः इति सन्ति। तेन अत्र वञ्च धातोः गतौ इत्यर्थे किं भवति? तत्र पुनः अनुवृत्ति अस्ति। चजोः अनन्तरं कु इति अनुवर्तते, तदनन्तरं न इति अनुवर्तते, न इत्यपि अनुवर्तते। तत्र एवम् अनुवृत्ति अस्ति। चचोः घु इति अनुवर्तते, न क्वातेः इति सूत्रात् न इति च अनुवर्तते। तर्हि अत्र वञ्च धातोः गत्यर्थे, वञ्च धातु गत्यर्थे विद्यमानात् वञ्च धातोः किं भवति? अवयवस्य चकारस्य कुत्वं न भवति, खित्तया ण्यत् प्रत्यये परे इति। चचोः घु घिण्यतोः इति सूत्रेण यद् नित्वं प्राप्यते तस्य नित्वस्य निषेधः क्रियते अत्र अनेन सूत्रेण। अत्र एवमस्ति। अर्थात् तत्र पश्यतु, काशिकां पश्यामः। वञ्चेः अङ्कस्य गतौ वर्तमानस्य कवर्गादेशः न भवति इति अर्थः। तत्र वञ्चेः अङ्कस्य गतौ वर्तमानस्य, तत्र गतौ वर्तमानस्य, गतार्थे गत इति अर्थे वर्तमानस्य, अर्थात् गन्तुं योग्यं स्थानम् इत्यादि अर्थे वञ्च्यम् इति प्रयोगः भवति। वञ्च्यम् इति प्रयोगः भवति। तत्र कुत्वं न इति सिद्धान्तकौमुदीकारः वञ्च्यम् इति अत्र दत्तमस्ति। मनोरमायां पश्यामः, वज्र्गतौ इति कुत्वं नेति तावदेव अस्ति। अन्यत् किमपि तत्र विशेषतया वक्तव्यं नास्ति। तत्र चचोः कु खिण्यतोः इत्यतः कुग्रहणस्य, न क्वादेः इत्यतः न इत्यस्य च अनुवृत्तेः इत्यर्थः। अनुवृत्ति तु मया पूर्वम् उक्तम्। तर्हि अन्ततो गत्वा सूत्रस्य अर्थः कः? वञ्चेः अङ्कस्य गतौ वर्तमानस्य कवर्गादेशः न भवति इत्यर्थः। तत्र गत्यर्थे विद्यमानात् वञ्च धातोः अवयवचकारस्य कुत्वं न भवति, घित् प्रत्यये ण्यत् प्रत्यये च परे इत्यर्थः। ण्यत् प्रत्यये च परे इत्यर्थः। इति एवम् अस्य सूत्रस्य अर्थः भवति। सामान्य यदा यदा अनुवर्तते, यदा पूर्वं वयं दृष्टवन्तः तदेव आसीत्। प्रयाचानुयाजु यज्ञाङ्गे इत्यत्रापि वयम् एतदेव दृष्टवन्तः। ततः पूर्वतनसूत्रेपि एतदेव दृष्टवन्तः। इत्युक्ते तत्र विषयः समानः। कुत्वनिषेधः अत्र क्रियते, कुत्वनिषेधः अत्र क्रियते। रैट्? तर्हि उदाहरणं पश्यामः। वञ्च्यम् इति उदाहरणं दत्तमस्ति। वञ्च्यम् इति उदाहरणं दत्तमस्ति। पश्यामः। अत्र
वञ्च धातु एतत् नास्ति। वञ्च इति धातु अस्ति न, वञ्चु गतौ इति धातु तत्र अस्ति। पश्यतु, वञ्चु गतौ इति वञ्च उभयत्र अपि अस्ति, इतोपि अपरमपि अस्ति, तत् पूर्वं दृष्टम् अस्माभिः। वञ्चयति इत्यादि रूपं चिटि, वञ्चु गतौ इति अस्ति। तर्हि तत्र भुवादिगणे अस्ति वञ्चति, वञ्चतः, वञ्चन्ति इति रूपं भवति। तत्र कदाचित् एतस्य प्रयोगः स्यात्, कुत्रचित् न। एतत् बहु बहु अल्पतः एतस्य प्रयोगः बहु न्यूनः अस्ति। तेन अत्र उदाहरणगणे तत्र तद् प्रयोगगणे नास्ति तत्। अस्तु नाम तत्र इदानीं पश्यामः। वञ्चु इति धातु, मूलधातु वञ्चु इति अस्ति। तर्हि तत्र उकारः इत्तस्ति, उकारलोपानन्तरं वञ्च इति अवशिष्यते, वञ्च इति अवशिष्यते। तत्र वञ्च धातोः तत्र किं भवति? वञ्च धातोः ऋहलोर्ण्यत् इति सूत्रेण ण्यत् प्रत्ययः। वञ्च इति अस्ति। वञ्च इति धातोः ण्यत् प्रत्ययः। ण्यत् प्रत्ययः इत्युक्ते या भवति, तावदेव अस्ति। या भवति, वञ्च या इति भवति। तत्र किं भवति? संहिता भवति, वर्णसम्मेलनं भवति, संहिता भवति। संहिता भवति चेत् वञ्च्या इति भवति। संहिता भवति चेत् वञ्च्या भवति। वञ्च्या इत्यस्मात् सुप्रत्ययः भवति। वञ्च्या इत्यस्मात् सुप्रत्ययः सुप्रत्ययः अभवत्। तदनन्तरं पुनः किं भवति? वञ्च्यम् इति अस्ति, नपुंसकलिङ्गं रूपमस्ति। तेन कारणेन सुप्रत्ययस्य स्थाने किं भवति? अम् इति आदेशः भवति। अतो अम् इति सूत्रं वञ्च्या अम् इति अभवत्। वञ्च्या अम् इति अमिपूर्वः इति सूत्रेण पूर्वरूपे एकादेशे तत्र किं भवति? वञ्च्यम् इति रूपं भवति। वञ्च्यम् इति रूपं भवति, रैट्? इति प्रक्रिया अस्ति तस्य। तदेव तत्र दत्तमस्ति। कुत्वं न इति अस्ति। पश्यामः। वञ्चेर्गतौ इति अस्ति। पश्यतु, कुत्वं न, वञ्च्यम् इति अस्ति। गतौ किम् इति सूत्रे गतौ इति किमर्थं? सूत्रे सः प्रश्नः, गतौ इति किमर्थं? गतौ इति किमर्थम् अस्ति? तर्हि उक्तं, यदा गत्यर्थकत्वं नास्ति, एतस्य गत्यर्थकत्वं नास्ति चेत् तत्र कुत्वं भवति। तद् दर्शयितुमेव तत्र गतौ इति दत्तं। यदा उदाहरणाय वङ्क्यं काष्ठम् इति, काष्ठम् इति अस्ति, कुटिलीकृतम् इत्यर्थः। तत्र वङ्क्यम् इति शब्दः, वङ्क्यम् इत्यस्य कः अर्थः? कुटिलीकृतम् इत्यर्थः। तदपि वञ्चधातोः निष्पन्नः शब्दः अस्ति, वङ्क्यम् इति। तत्रापि ऋहलोर्ण्यत् इति ण्यत्तु प्रत्ययः अस्ति वङ्क्यम् इत्यत्र। परन्तु तत्र वैशिष्ट्यं नाम गतौ इति अर्थः नास्ति। गतौ इति अर्थः नास्ति इति कृत्वा तत्र किमस्ति? चचोः कुखिण्यतोः इति सूत्रेण तत्र कुत्वं भवति। कुत्वं भवति चेत् वङ्क्यम् इति रूपं भवति। तत्र वङ्क्यं काष्ठम् इति भेदः। यदा गतौ अर्थे वञ्च्यम् इति रूपं भवति, गत्यर्थकत्वं नास्ति, वङ्क्यम् इति रूपं भवति। तस्य अर्थः किमस्ति? कुटिलीकृतम् इत्यर्थः भवति। तत्र कुटिलीकृतम् इत्यर्थः तस्य। अग्रिमं सूत्रम् ओकः उचः के इति अस्ति। ओकः उचः के इति अग्रिमं सूत्रम्। ओचः उकः ओकः उचः के इति। तत्र किं किम् अस्ति इति पश्यामः वयं। तत्र अग्रिमं सूत्रम् ओचः
उकः ओकः उचः कि त्रिपदं सूत्रम् ओचः ओकः इति प्रथमा एकवचनम् उचः इति षष्ठी एकवचनं के इति सप्तमी एकवचनं के इति सप्तमी एकवचनम् इति तत्र पदत्रयमस्ति अत्रापि एवमेवमस्ति ओक उच के इति तत्र उचेः तत्र किं भवति ओकः प्रथम एकवचनम् इति अहम् उक्तवान् तत्र अनुवृत्तिः अस्ति यथा पूर्वं चचोः घिण्यतोः इति सूत्रेण तत्र चचोः इति सूत्रात् तत्र किं भवति अनुवृत्तिः भवति चचोः कुघिण्यतोः इति अनुवृत्तिः चचोः कु इति अनुवृत्तिः भवति न क्वातेः इति सूत्रात् न इति अनुवर्तते तत्र तदपि अस्ति तदनन्तरं पुनः अग्रे किमस्ति न इति अनुवर्तते तावदेव अङ्कस्य इत्यधिकारः अङ्कस्य इत्यधिकारः एतस्य वैशिष्ट्यं नाम एतत् सूत्रं किञ्चित् भिन्नप्रकरणात् अस्ति भिन्नप्रकरणात् दृश्यते अर्थात् एकनिमेषः मम अत्र किञ्चित् समस्या अस्ति रैट् अङ्कस्य इत्यधिकारः भवन्तः लक्षितवन्तः स्युः एतस्य सूत्रस्य संख्या सप्तमाध्यायस्य तृतीयपादस्य चतुष्षष्टितमं सूत्रमस्ति एतत् अत्र पश्यतु संख्या यदा इतः पूर्वतनसूत्रं तथा नासीत् तत्र वयं दृष्टवन्तः तत्र वञ्चेर्गतौ इति सूत्रसंख्या तु आसीत् अस्माकं प्रकरणं वञ्चेर्गतौ अपि सप्तमाध्याये एतत् सर्वं तत्र एतत् सर्वं सप्तमाध्यायस्य पश्यतु एतत् सर्वं भवन्तः पश्यन्तु एतत् अहं यदा आदौ वक्तुं किञ्चित् मम अनवधानेन अहं न उक्तवान् यदा तत्र त्रितः अमावास्यतन्यतरस्याम् इति सूत्रे अस्माकं सद्य यत् प्रकरणं चलति तत् तत्र किञ्चित् स्थगितमस्ति तदनन्तरं यत्किमपि अत्र अग्रे चलति तत्सर्वम् आनुषङ्गिकसूत्राणि सप्तमाध्यायस्य सप्त अनन्तरम् एतदपि अस्ति पश्यतु एतत् सर्वं वस्तुतः सप्तमाध्यायस्य सूत्राणि चलन्ति अत्र एतदनन्तरम् अग्रे कानिचन सूत्राणि इतोपि सन्ति तदनन्तरम् इतः ओरावश्यके इति सूत्रम् अग्रे आयाति ततः आरभ्य पुनः अस्माकं पुनः वयं प्रकरणं प्रति आगच्छामः तावत्पर्यन्तम् आनुषङ्गिकं प्रकरणं चलति अस्तु नाम ओक उचः के इति उक्तम् उच धातु उच इति धातु अस्ति उच धातोः कप्रत्यये परे अत्र विषयः किञ्चित् भिन्नः आनुषङ्गिकं सूत्रं कप्रत्यये परे किं भवति उच तत्र किं भवति कप्रत्यये परे उच धातोः किं भवति गुणः कुत्वं च निपातनं करोति तत्र गुणः अनन्तरं कुत्वम् एतयोः द्वयोः निपातनम् अत्र भवति अनेन सूत्रेण किं निपातयति गुणः अनन्तरं कुत्वम् एतद्द्वयं निपातयति किमर्थं निपातनं भवति तद्वयं पश्यामः उच इति धातुः अस्ति उच धातोः एषः विषयः अस्ति तत्र ओकः इति रूपमस्ति ओकः इति तत्र अस्ति ओकः इत्युक्ते शकुन्तः अथवा वृषलः इत्यादि अर्थे ओकः इति शब्दस्य प्रयोगः शकुन्तः नाम पक्षिविशेषः शकुन्तः नाम पक्षी अस्ति अथवा तत्र वृषलः इत्यर्थः वृषलः शूद्रः सेवकः इत्यर्थे तत्र एतत् सर्वं तस्य अर्थः भवति ओकः इत्युक्ते ओकः इति अपरः कश्चन शब्दः अपि अस्ति पर्यावरणम् इत्यर्थे ओकस्तन्त्रम् इति ओकः इति ओकस् इति भिन्नः शब्दः अस्ति तत्र दिवौकसः इति शब्दं भवन्तः जानन्ति दिवौकसः इति दिवम् औकस् यस्य सः इति दिवौकसः देवाः दिवं यस्य निवासस्थानम् अस्ति इति तर्हि ओकस् इति निवासस्थानेपि अस्ति तेन कारणेन एन्वैरन्मेण्ट् इत्यस्य कृते ओकस्तन्त्रम् इत्युच्यते ओकस्तन्त्रम् इत्युक्ते एन्वैरन्मेण्ट् अथवा भवन्तः किं वदति तस्य एन्वैरन्मेण्ट् एव तस्य अर्थः पर्यावरणम् इत्यर्थे ओकस्तन्त्रम् इति उच्यते तत्र
पश्यामः वयम् उच् धातोः किमर्थं वस्तुतः तत्र करणीयं भवति तत्र तस्य कारणमस्ति तत्र निषेधः भवति तेन कारणेन तद् वयं पश्यामः इदानीं अत्र किं किम् अस्ति इति पश्यामः पश्यतु काशिका उचेर् धातोः के प्रत्यये परे ओकः इति निपात्यते इति सूत्रार्थः इति अस्ति तत्र एवं सूत्रार्थः अत्र अस्ति सिद्धान्तकौमुद्यां किमस्ति उचेः गुणकुत्वे निपात्यते के परे इति तत्र अस्ति समानमेव लघुभेदेन सह लघुशब्दभेदेन सह तत्र उचेः धातोः के प्रत्यये परे ओकः इति निपात्यते इति तत्र किं पुनरत्र निपात्यते उक्तं कुत्वं गुणं च तत्र न्योको गृहम् इत्यादिकं दत्तमस्ति न जानामि तत्र मम प्रामाणिकता नास्ति तत्र बहवः बहुत्र तत्र मुद्रणदोषाः सन्ति इति कृत्वा ओकः शकुन्तवृषणौ इति कौमुदीं स्वीकृत्य वयम् अग्रे गच्छामः तत्र ओकः इति वयं पश्यामः धातुः अस्ति कः धातुः उच इति धातुः उच इति धातुः तत्र उच धातोः तत्र किं भवति प्रथमान्तमस्ति तत्र उच धातु दिवादि तत्र दिवादिगणे अस्ति पश्यामः उच्यति उच्यतः उच्यन्ति इति उच समवाये टुगेदर टू बी कलेक्टेड इत्यादि अर्थे तस्य प्रयोगः अस्ति तत्र तस्मात् उच धातोः किं परस्मैपदी अस्ति धातु उच्यति उच्यतः उच्यन्ति इत्यादि रूपाणि तत्र भवन्ति तत्र एवमस्ति इदानीं एतस्य प्रक्रियां पश्यामः तत्र किं वैशिष्ट्यं नाम किम् अस्ति इति धातु अस्ति उच धातोः कप् प्रत्ययः इगुपध ज्ञाप्रीकिरः कः इति एकं सूत्रमस्ति इतोपि अग्रे वयं पठामः तत् सूत्रं किं सूत्रमस्ति इगुपध ज्ञाप्रीकिरः कः इति सूत्रम् एवमस्ति पश्यामः इगुपध ज्ञाप्रीकिरः कः इति सूत्रम् एतत् सूत्रम् इदानीं विवरणं न करिष्यामि केवलं सूत्रं पश्यतु एतेन सूत्रेण तत्र कप् प्रत्ययः विधिविहितः अस्ति इगुपध इक् उपधायां येषां धातूनां भवति एतद् वयं तृतीय अध्यायस्य प्रथमपादस्य सूत्रम् एतद् अस्माकं प्रकरणे अन्तर्भूतमस्ति कृदन्तप्रकरणे वयम् अग्रे पठामः एतत् सूत्रं तेन कारणेन अस्मिन् सन्दर्भे अहम् एतस्य सूत्रस्य विवरणं न करिष्यामि केवलं सूत्रं पश्यतु नोट् कृत्वा स्थापयतु इगुपध ज्ञाप्रीकिरः कः इति सूत्रमस्ति तत्र इदानीं पश्यामः उच क इति भवति तत्र ककारस्य इत्संज्ञा लोपः भवति तर्हि किं भवति लशक्वदद्धिते इति सूत्रमस्ति लशक्वदद्धिते इति सूत्रेण तत्र एतस्य लोपः भवति तर्हि उच अ इति भवति तत्र उच अ इति भवति चेत् तत्र किमस्ति पुगन्धलघुपथस्य इति गुणं भवितुम् अर्हति परन्तु तत्र कित् अस्ति इति कृत्वा तस्य निषेधः भवति ज्ञातं कारणं पुगन्धलघुपथस्य इति सूत्रेण तत्र उ इत्यस्य गुणः भवितुम् अर्हति परन्तु नियमः अस्ति कित् प्रत्यये परे गुणवृद्धिनिषेधः अस्ति किङिति च इति सूत्रमस्ति तेन कारणेन अत्र किं न भवति गुणः न भवति इति कृत्वा आचार्यः किं करोति अत्र गुणः निपात्यते आचार्येण निपात्यते अत्र गुणनिषेधः अस्ति खलु गुणनिषेधः अस्ति इति कृत्वा अत्र गुणः निपातितः तदनन्तरं किमस्ति तदभवत् तदनन्तरं पुनः कित् नित् प्रत्ययः परे नास्ति तत्र कप् प्रत्ययः परे अस्ति इति कृत्वा चकारस्य कुत्वं न भवति कित् अथवा नित् प्रत्ययः परे अस्ति चेत् किं भवितुम् अर्हति तत्र नित्वं हित् प्रत्ययः नित् प्रत्ययः परे अस्ति चेत् तत्र चजोः कुघिण्यतोः इति सूत्रेण
कुत्वं भवितुम् अर्हति स्म। इदानीं कुत्वं तु न भवति, तेन कारणेन कुत्वमपि अत्र किं करोति, निपात्यते। तर्हि एवम् एवं भवति। पश्यतु, ओक अ, तेन कारणेन अत्र निपातनद्वयं। किं किं निपातितम्? उ इत्यस्य गुणः ओकारः, च इत्यस्य कुत्वं ककारः। एतद्वयम् अनेन सूत्रेण निपात्यते। कारणम् एतत् सूत्रमपि स्वाभाविकतया विधिसूत्रेण भवितुं नार्हति, विधिसूत्रेण न भवितुम् अर्हति। कारणम् उ इत्यस्य गुणः भवितुम् अर्हति पुगन्तलघुपदस्य, परन्तु किङिति च इति निषेधः। चचोः गुहिण्यतोः इति कुत्वं भवितुं कित् प्रत्ययः अथवा ण्यत् प्रत्ययः परे अपेक्षितः, उभयमपि नास्ति। तेन कारणेन कुत्वमपि भवितुं नार्हति। सो एतद्वयम् आचार्येण निपातितः। तेन किं भवति, इदानीं प्रातिपदिकम् ओक इति प्रातिपदिकं भवति। संहितायाम् ओक इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये ऋत्वे विसर्गे ओकः इति रूपं भवति। ओकः इति रूपं भवति इति एतस्य। ओकः शकुन्तवृषणौ इति उक्तम्। ओकः शकुन्तवृषणौ इति अस्ति। तत्र एवमस्ति, तत्र इतः पूर्वं तत्र खञ्जप्रत्ययः अपि अस्ति। खञ्जप्रत्ययस्य अपि प्रकरणं तत्र चलति। तर्हि आचार्यः पृच्छति, तत्र वयम् ओकः उचः इति कारणापेक्षया एतस्मात् शब्दात् यदि खञ्जप्रत्ययं कुर्मः तर्हि एतद् भवत्येव, एतद् द्वयमपि भवति। यदि कप्रत्ययस्य स्थाने, पश्यतु, कप्रत्ययस्य स्थाने किं भवति, कप्रत्ययस्य स्थाने यदि वयं किं कुर्मः, खञ्जप्रत्ययं कुर्मः, अत्र कप्रत्ययः कृतः, तस्मिन् स्थाने यदि खञ्जप्रत्ययः क्रियते इति चिन्तयतु। खञ्जप्रत्ययः क्रियते चेत् गित्त भवति इदानीं, तेन कारणेन कुत्वं भवितुम् अर्हति। अनन्तरं खञ्जप्रत्ययः कित् नास्ति, तेन कारणेन गुणः अपि भवितुम् अर्हति। तर्हि विशेषतया एतस्य सूत्रस्य आवश्यकता का इति प्रश्नः। यदा कप्रत्ययं करोति चेदपि खञ्जप्रत्ययं करोति चेदपि लोपोत्तरं किम् अवशिष्यते, अनुबन्धलोपे सति किम् अवशिष्यते, अ इत्येव अवशिष्यते। तत्र रूपं तु प्राप्नोति एव। अनन्तरं भवते एकसूत्रस्य लाभः अपि अस्ति। एतस्य सूत्रस्य आवश्यकता नास्ति। ओक उचः के इति आवश्यकता नास्ति। खञ्जप्रत्ययः क्रियते, खित् अस्ति खलु, खञ्जप्रत्ययः खकारः इत्यस्ति, तर्हि खित् अस्ति। खित् अस्ति इति कृत्वा तत्र किं भवितुम् अर्हति, कुत्वं तु भवति, चचोः कुखिण्यतोः इति। एषः प्रत्ययः कित् नास्ति, कित् नास्ति इति कृत्वा पुगन्तलघुपदस्य इति गुणः अपि भवितुम् अर्हति। सो ओक इति भवत्येव, गुणः अपि भवति, कुत्वमपि भवति, खञ्जप्रत्ययः अस्ति चेत्। तर्हि पुनः किमर्थं तत्र खञासिद्धे पुनः किमर्थम् इदं सूत्रं, स्वरनिमित्तम् इदं सूत्रं। पश्यतु, अहं सर्वदा वदामि, बहूनां प्रत्ययानां तत्र अनुबन्धविधानं स्वरनिर्णयार्थमस्ति। स्वरविधायकाः बहवः अनुदात्तवर्णाः। अत्रापि एवमस्ति। यदा तस्य कारणमस्ति अन्दोदार्थमिदम् इति उक्तम्। अन्दोदात्तार्थमिदम् किमुक्तं तत्र पश्यतु, इगुपदलक्षणः कः, खञासिद्धे खञ्जप्रत्ययेनैव रूपे प्राप्ते अन्दोदात्तार्थमिदम् इति उक्तम्। अर्थात् अन्दोदात्तस्वरः तत्र अपेक्षितः अस्ति। तेन कारणेन तत्र किमस्ति, एतद् दत्तमस्ति। अन्यथा कप्रत्ययः नास्ति चेत् अन्दोदात्तः न भवति। कप्रत्ययः अस्ति इति कृत्वा तत्र अन्दोदात्तः भवति, अन्यथा न भवति। एकनिमेषः, अत्र किमपि अस्तु। तत्र एवमस्ति, एकं सूत्रमस्ति, यदि खञ्जप्रत्ययं करोति चेत् नित्यादिर्नित्यम् इति एकं सूत्रमस्ति। नित्यादिर्नित्यम्, नित्यादिर्नित्यम् इति सूत्रेण आद्युदात्तः भवति स्म। नित्यादिर्नित्यम्, नित्यादिर्नित्यम् इति सूत्रमस्ति। स्वरप्रकरणे आयाति, स्वरप्रकरणविषयः एषः। नित्यादिर्
एतत् सूत्रमस्ति पश्यतु अत्र सूत्रं दृश्यते नित्यादेर्नित्यम् इति सूत्रमस्ति एतेन सूत्रेण तत्र आद्युदात्तः भवति स्म आदिस्वरः नित्यम् उदात्तः भवति इति अस्ति पश्यतु नित्य प्रत्यये परे नित्य प्रत्यये च परे प्रकृति प्रत्यय समुदायस्य आदिस्वरः नित्यम् उदात्तः भवति अत्र उदात्तः अपेक्षितः न अत्र अन्तोदात्तः अपेक्षितः अस्ति अन्तोदात्तस्य अपेक्षा अस्ति इति कृत्वा अत्र किं कृतं कप् प्रत्ययः विहितः अन्यथा खञ् प्रत्ययेन एतत् कार्यं भवति स्म एकसूत्रस्य लाभः अपि आसीत् एकसूत्रं वयं एकसूत्रस्य उपदेशस्य आवश्यकता नासीत् इत्यर्थः एतावदेव एतस्मिन् विषये विवरणीयमस्ति भवद्भिः ज्ञातम् इति मन्ये विषयः अवगतः इति मन्ये अग्रे गच्छामः इदानीम् एतत् सूत्रं पूर्णं समाप्तम् ओक उचः के इति उचेः गुणकुत्वे निपात्येते के परे ओकः शकुन्दवृषलौ तत्र शकुन्दवृषलौ इति ईकुपधज्ञाप्रीकिरः इति कः इति लक्षणः कः खञासिद्धे अन्तोदात्तम् अन्तोदात्तार्थमिदं सूत्रम् इति अस्ति खञासिद्धे अन्तोदात्तार्थम् अस्तु तत्र अभवत् तदनन्तरं पुनः अग्रिमं सूत्रमस्ति तत्र ण्य आवश्यके इति सूत्रमस्ति ण्य आवश्यके ण्य आवश्यके इति सूत्रम् ण्य आवश्यके इति सूत्रस्य संख्या का अस्ति 2881 ण्य आवश्यके इति सूत्रम् इदानीं द्रष्टुं शक्यते कुत्वं न इति कौमुदीकारः कुत्वं न इति ण्ये इति सप्तमी एकवचनम् आवश्यके इति सप्तमी एकवचनम् ण्ये आवश्यके इति द्विपदं सूत्रम् चचोः कु घिण्यतोः इत्यस्मात् तत्र अनुवृत्ति अस्ति चचोः कु इति अनुवर्तते न क्वादेः इति सूत्रात् न इति अनुवर्तते चचोः कु घिण्यतोः इति कु न क्वादेः इति न इति एतावत् अनुवृत्ति अस्ति अङ्गस्य इति अधिकारः अङ्गस्य कुत्वं न इत्यर्थः अङ्गस्य इति यत्र यस्मात् प्रत्ययविधिः भवति तत्र ण्ये परतः आवश्यके अर्थे कवर्गः न भवति इति अस्ति ण्ये परतः आवश्यके अर्थे तत्र किं न भवति तत्र कवर्गः न भवति इति अस्ति कवर्गः न भवति इति तत्र दत्तमस्ति अर्थात् ण्ये प्रत्यये परे किं भवति आवश्यके अर्थे ण्ये प्रत्यये परे कुत्वं न भवति कवर्गः न भवति इत्युक्ते कुत्वं न भवति इत्यर्थः कुत्वं न भवति आवश्यके अर्थे अन्य सर्वार्थेषु न भवति आवश्यके अर्थे भवति तत्र कुत्वं न बहु सरल तत्र अधिकं कुत्र सरलं सूत्रं कुत्रचित् विवरणम् अधिकं किमपि नास्ति तत्र पश्यतु कुत्वं न इति अस्ति तत्र एतावदेव अस्ति विवरणं मनोरमायामपि अधिकं किमपि नास्ति मनोरमायाम् एवमेव शेषपूरणार्थम् इदम् इति कुत्वं न इति उक्तम् अर्थात् सूत्रार्थः विस्तरेण आवश्यके अर्थे विहित ण्यप्रत्यये परे चकारजकारयोः कुत्वं न स्यात् इत्यर्थः इत्युक्ते आवश्यके अर्थे विहित ण्यप्रत्यये परे आवश्यके अर्थे विहित ण्यप्रत्यये परे किं न भवति चजोः कुत्वं न स्यात् इत्यर्थः न चजोः कुत्वं न स्यात् इत्यर्थः तत्र एवमस्ति तत्र एकं सूत्रमस्ति एकं सूत्रम् अस्माभिः अस्मिन् सन्दर्भे द्रष्टव्यमस्ति एतत् सूत्रम् एकवारं द्रष्टव्यं कृत्याश्च इति एकं सूत्रमस्ति कृत्याश्च वयं पठामः एतत् सूत्रं किञ्चित् कौमुदी कथमस्ति कौमुदी प्रक्रियादृष्ट्या अस्ति
प्रक्रिया अस्ति कौमुद्याः लक्ष्यं काशिका इव न भवति कौमुद्याः लक्ष्यं तद् प्रक्रिया इति कृत्वा यत्र यत्र प्रक्रिया निमित्तं कदाचित् अग्रे पृष्ठतः इति भवति तेन पश्यतु कृत्याश्च इति एकं सूत्रं कृत्याश्च इति सूत्रस्य आवश्यक आधमर्ण्ययोः वर्तते तत्र एवमस्ति ण्यप्रत्यय विधायकं सूत्रमस्ति एतद् आवश्यक आधमर्ण्यादयोरित्यर्थः तत्र ण्यप्रत्यय विधायकं सूत्रमस्ति कृत्याश्च इति कृत्याः च इति तत्र एवमस्ति तर्हि कृत्याश्च इति अनेन ण्यत् प्रत्ययः भवति ण्यत् प्रत्ययः तत्र भवति ण्यत् प्रत्ययः भवति चेत् एतस्मिन् विषये अहं पुनः अनन्तरं भवतां पुरतः विवरणं करिष्यामि कारणं तत् सूत्रम् अग्रे आयाति तेन कारणेन इदानीम् आवश्यकता नास्ति केवलम् एतद् दर्शयितुम् अहं तद् उक्तवान् प्रकरणे अस्ति अग्रे पूर्वकृतप्रकरणे एतानि सर्वाणि सूत्राणि आयान्ति अस्तु तर्हि तत्र ण्यप्रत्यये तत्र यकारः अवशिष्यते तत्र किमस्ति पच् धातु अस्ति पच् धातु इदानीं दर्शनीयं नास्ति बहुवारं वयं पच् धातुं दृष्टवन्तः तेन कारणेन तस्य आवश्यकता नास्ति इदानीं पच् धातु वयं बहुवारम् अभवत् इति अत्र वयं पश्यामः इदानीं पच् तत्र एवमस्ति आवश्यकार्थः दर्शनीयः इति कृत्वा अवश्य इति उपपदमस्ति अवश्य इति उपपदेन सह किमस्ति पच् धातु अस्ति तदनन्तरं ण्यप्रत्ययः तत्र ण्यप्रत्यये चुटु इति सूत्रेण नकारस्य लोपे अवशिष्यते या इति या अवशिष्यते अवश्य पच् या इति अवशिष्यते तत्र अनेन सूत्रेण कुत्वनिषेधः क्रियते तत्र पश्यामः वयं तत्र ण्यत् अस्ति तत्र कुत्वनिषेधः क्रियते पच् इति धातु पच् धातोः ण्यत् प्रत्ययः परे अस्ति इति कृत्वा पच् धातोः किं भवितुम् अर्हति चचोः कुखिण्यतोः इति सूत्रेण तत्र कुत्वं भवितुम् अर्हति एतस्य चकारस्य स्थाने ककारः भवितुम् अर्हति चचोः कुखिण्यतोः इति ण्यत् अस्ति खलु परे ण्यत् परे अस्ति तदनन्तरं पुनः पच् धातुः अस्ति चकारः अस्ति तर्हि तस्य चकारस्य स्थाने कुत्वं भवितुम् अर्हति परन्तु तस्य कुत्वस्य अनेन सूत्रेण निषेधः क्रियते अर्थात् कुत्वं न इति बाध्यते न आवश्यके इति सूत्रेण तत्र कुत्वं न तर्हि अवश्य पच् य इति भवति अवश्य पच् य इति स्थिते तत्र किं भवति तत्र अत उपधायाः इति सूत्रेण उपधा वृद्धिः भवति चेत् अवश्य पाच या इति रूपं भवति अवश्य पाच इति भवति तत्र एवमस्ति मूलतः अवश्यम् इति अस्ति एतद् किञ्चित् मूलतः अवश्य इति नास्ति मूलतः तत्र अस्ति अवश्यम् इति अस्ति अवश्यं पाच या इति अभवत् इदानीम् एकभाष्यवाक्यमस्ति एकभाष्यवचनेन तत्रत्य मकारस्य लोपः भवति एकभाष्यवचनमस्ति तेन तस्य लोपः भवति तत्र दर्शयामि तत्र कौमुद्यामस्ति तद् अवश्यं पाच्यम् इत्यत्र मनोरमायां पश्यामः तदस्ति वा इति एकं वाक्यमस्ति तत्र सूत्रं किमपि नास्ति तत्र एकं वाक्यमस्ति मनोरमायां नास्ति अत्र कुत्रापि काशिकायां वा कुत्रापि अस्ति अहं दृष्टा तत्र लुप्येदवश्यमः कृत्ये तुं काम मनसोरपि इति एकं वाक्यमस्ति एकवारं पश्यतु अत्र पश्यतु अत्र लुभ्येत इति किमपि दत्तमस्ति अहं पश्यामि एतत् कुत्र अस्ति इति वस्तुतः ममापि तस्मिन् विषये किञ्चित् भाष्यं न दृष्टवान् एतेषु दिनेषु मम व्यस्तता कारणेन परन्तु लुप्येत इति स्यात् तद् कुत्रचित् पुस्तके लुम्पेद दृश्यते कुत्रचित् लुभ्येद दृश्यते परन्तु अहं पश्यामि लुप्येद अवश्यमः
कृत्ये इति स्यात् इत्युक्ते अवश्यम् इत्यस्य मकारस्य तत्र लोपः भवति इति एतद् इति अवश्यमः मकारलोपः इति अस्ति तत्र कारिका वर्तते एषा कारिका अस्ति प्राचीनवैयाकरणसिद्धा कारिका इति धातोस्तन्निमित्तस्यैव इति सूत्रम्। कारणम् अहम् इदानीं तद् इदानीं भाष्यं न स्मरामि तावत् तेन तत्र अस्तु नाम तत्र लुप्येत इत्येव स्यात् कथमस्ति भवती कारिकां स्मरति पूर्णम् हाँ तत्र धातोस्तन्निमित्तस्यैव इति सूत्रे लिखितं वर्तते लुम्पेदवश्यमः प्रत्येकं काममनसोरपि तपोवान् अस्तु न तर्हि अत्र अनेन वाक्यानुसारम् अत्र किं भवति अनेन वाक्यानुसारम् एतस्य अवश्य इति भवति तत्र अवश्य इति भवति एतत् मकारस्य लोपः भवति तदनन्तरं किं भवति पा च य एवं भवति अवश्यपाच्य इति प्रातिपदिकं भवति अवश्यपाच्य इति प्रातिपदिकं भवति अवश्यपाच्य इति प्रातिपदिके सति पुनः तत्र किं भवति अवश्यपाच्यम् इति भवति तदनन्तरं सुप्रत्ययः सुप्रत्ययः सुप्रत्ययस्य किं भवति सुप्रत्ययस्य पुनः अमादेशः अमादेशः अमादेशे पुनः पूर्वरूपे किं भवति अवश्यपाच्यम् इति रूपं भवति अवश्यपाच्यम् इति रूपं भवति यदा अवश्यवाच्यम् इति तत्र भवति अन्यथा पाक्यम् इति भवति अन्यथा ण्यत्तु प्रत्यये परे पाक्यम् इति रूपं भवति पाक्यम् इति भवति पश्यतु अत्र यदा यदि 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 आवश्यके इति किम् इति प्रश्नः तर्हि पाक्यं वाक्यम् इति वच् धातुः अस्ति चेत् वाक्यम् इति भवति पच् धातुः अस्ति चेत् वाक्यम् एतदेव एतस्मिन् सूत्रविषये वक्तव्यमस्ति न आवश्यके कुत्वं न अवश्यपाच्यम् इति उदाहरणम् अवश्यम् अवश्यम् अवश्यं पूर्वक पच् धातु इति तत्र अस्ति अस्तु नाम अग्रिमं सूत्रमस्ति तत्र यज याच रुच प्रवर्ध प्रवचर्चश्च इति अग्रिमं सूत्रम् तत्र यज याच रुच प्रवच रुच रुच इति अस्ति रुच अर्च्यम् इति एतावत् धातूनां विषये विवरणम् अस्ति एवमस्ति सूत्रस्य उच्चारणं पुनरेकवारं शृणुमः तत्र यच यजश्च याचश्च रुचश्च प्रवचश्च ऋजुच तेषां समाहारद्वन्द्वः अस्ति तत्र यच याच रुच प्रवचर्च इति तस्मात् इति यजराज रुच प्रवचर्चः इति तत्र अस्ति एतेभ्यः तत्र पञ्चम्यन्तमस्ति अत्र षष्ठी एकवचनम् इति दृश्यते परन्तु मम दृष्ट्या पञ्चमी एकवचनं भवति कारणं तस्मात् ण्ये प्रत्यये परे एतेभ्यः धातुभ्यः ण्ये प्रत्यये परे कुत्वं न इति सूत्रस्य अर्थः तेन कारणेन अत्र षष्ठी एकवचनम् इति अत्र यदा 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 वेब्सैट् मध्ये दर्शयति तद् वस्तुतः चिन्त्यं तस्मिन् विषये चिन्त्यमस्ति मम दृष्ट्या तत् पञ्चमी एकवचनमस्ति पञ्चमी एकवचनं भवति चेदेव तत्र सूत्रम् एतत् भवति ण्ये प्रत्यये परे इति अस्ति तत्र ण्ये प्रत्यये परे इति पञ्चम्यन्तात् ण्ये प्रत्यये परे इति एकः अर्थः भवति कर्तुं शक्यते षष्ठी ण्ये प्रत्यये परे यज इत्यादीनाम् इत्यर्थे षष्ठी एकवचनमपि कर्तुं शक्यते अस्तु नाम ण्ये प्रत्यये परे यज याच रुच प्रपूर्वक वच अनन्तरं रुच एतेषां चकार चकारयोः कुत्वं न भवति अतः पञ्चम्यन्तेपि एतस्य कर्तुं शक्यते अनन्तरं षष्ठी अपि कर्तुं शक्यते चिन्ता नास्ति सूत्रार्थः स्पष्टः पूर्वतनं यदस्ति तदेव अनुवर्तते अत्रापि
ण्ये इति प्रत्यये परे चचोः इति अनुवर्तते कु इति अनुवर्तते नक्वादेः इति न अनुवर्तते पूर्वसूत्रात् ण्ये इति अनुवर्तते एतावत् अनुवृत्ति अस्ति एतत् सर्वम् अनुवर्तते तत्र किं किमस्ति पूर्वसूत्रात् चजोः अनन्तरं कु अनन्तरं न अनन्तरं णे एतत् सर्वम् अनुवर्तते अङ्गस्य इति अधिकारः अङ्गाधिकारसूत्रमस्ति अङ्गाधिकारे अस्ति एतत् रैट् तर्हि वयं पश्यामः अग्रे किमस्ति तत्र एतेषाम् उदाहरणानि द्रष्टव्यानि काशिका तु एवमस्ति काशिकां पश्यामः यज याच रुच प्रवच रुच प्रवच इत्युक्ते प्रपूर्वक वच धातु इत्येतेषां ने परतः किं भवति कवर्गादेशः न भवति कुत्वं न भवति इति अस्ति ने परतः इदानीम् एवमेवं तदेकैकम् अस्माभिः द्रष्टव्यमस्ति तत्र एकैकं धातुं पश्यामः अत्र प्रक्रियां तु अधिकं न करोमि एकं दर्शयामि तदनन्तरं वयम् अग्रे तत् पश्यामः परन्तु एतत् पश्यामः वयं धातुं पश्यामः तत्र प्रथम धातु अस्ति यज धातु अस्ति यज धातु तत्र कस्मिन् अर्थे भवति देवपूजा संगतिकरणेषु एतदस्ति धातु देवपूजा संगतिकरणदानेषु इति अर्थे यज धातु अस्ति यज देवपूजा संगतिकरणदानेषु इति अर्थे तत्र एवमस्ति तस्मात् किं भवति यज धातोः तत्र किं भवति ऋहलोर्ण्यत् इति सूत्रेण ण्यत् प्रत्ययः ऋहलोर्ण्यत् इति ण्यत् प्रत्ययः यज धातोः ण्यत् प्रत्ययः भवति चेत् अत्र किं भवति उदाहरणं वयं पश्यामः ण्यत् प्रत्ययः यज धातु य अनन्तरं यज धातोः ण्यत् प्रत्ययः ऋहलोर्ण्यत् इति अत्र पश्यतु ण्यत् प्रत्यये परे चचोः कुघिण्यतोः इति सूत्रेण अत्र कुत्वं भवितुम् अर्हति कारण ण्यत् प्रत्ययः परे अस्ति इति कृत्वा तत्र किं भवितुम् अर्हति चचोः कुघिण्यतोः इति सूत्रेण यज धातोः जकारस्य स्थाने कुत्वं भवितुम् अर्हति यग इति भवितुम् अर्हति यागः इत्यादिकं भवति खलु यागः इत्यादि शब्दे तत्र एवं भवति कुत्वं भवति अत्र ण्यत् परः परे अस्ति तर्हि अत्र कुत्वं भवितुम् अर्हति तस्य निषेधः क्रियते अनेन सूत्रेण यजयाच इति सूत्रेण अस्य कुत्वस्य निषेधः क्रियते ण्यपरे कुत्वं न इति तत्र ण्यपरे कुत्वं न इति कृत्वा तत्र किं भवति पुनः यज इत्येव भवति तत्र पुनः अत उपधायाः इति सूत्रेण तत्र दीर्घः तदनन्तरं पुनः य इति तत्र याज्य इति रूपं भवति याज्य इति प्रातिपदिकं याज्य इति प्रातिपदिकात् सुप्रत्ययः पुनः तस्य अमादेशः तेन किं भवति याज्यम् इति रूपं भवति याज्यम् इति रूपं भवति तत्र याज्यम् इति रूपं भवति एवमेव सर्वरूपाणि द्रष्टव्यानि अहं केवलम् इदानीं सर्वत्र एष एव नियमः नेक्स्ट एतस्ति तदपि पश्यामः वयम् अग्रिमधातुः अस्ति किं याच इति धातुः अस्ति याच इति धातुः अस्ति याच एतदस्ति याच धातु टु धातु पाठं द्रष्टुं किञ्चित् कौतुकं भवति इति अहं तत् सर्वं पश्यामः वयम् एतेन व्याजेन मिनिमं धातूनां परिचयः भवति अन्यथा कदा वयं धातुं पठामः अनन्तरं पञ्चधातून् स्वीकृत्य जीवनं पूर्णं चालयामः एवं सर्वे वयम् आहत्य 20 वा 25 धातून् जानीमः तदुपयुज्य अस्माकं यदा हिन्दी भाषायां लगता है इति शब्द इव तद् सर्वकार्येषु लगता है सर्वकार्येषु लगति तद् इति कृत्वा सर्वं चालयामः वयं संस्कृत आजीवनं 50 धातवः बस् जीवनं समाप्तं लेस् लगेज् मोर् कम्फर्टेबल इति अस्माकं पॉलिसी तद् न करणीयम् अस्माभिः अग्रे
लगेज् अधिकं स्वीकरणीयमस्ति तदर्थम् एषः यज्ञः अन्यथा एतत्तु विश्वविद्यालयेषु अपि पठन्ति किमर्थम् उपविश्य वयं प्रातःकाले एतादृशविस्तरेण किमर्थं पठामः इत्युक्ते विश्वविद्यालयस्य कक्षान्तर्गते महाविद्यालयस्य कक्षायां वा एतादृशविस्तरेण वयं कर्तुं न शक्नुमः अनन्तरं तत्र अवकाशदिनानि तत्र भिन्नभिन्नकारणानि भिन्नभिन्न एतेन विस्तरेण कार्यं न भवति एतेन कारणेन एषः यज्ञः एषः शास्त्ररक्षणयज्ञः अस्ति एषः एतद् 25 जनाः पुनः अग्रे तद् शास्त्रं जानीयुः इति अस्माकं लक्ष्यम् अस्तु नाम तत्र याच इति धातु टु याचृ याज्ञायाम् इति अस्ति टु याचृ याज्ञायाम् इति धातु अस्ति मूलधातु परन्तु अनुबन्धलोपे याच इति भवति तर्हि कस्यापि प्रश्नः स्यात् किमर्थम् एतत् सर्वम् एवमेवं वृथा स्थापयित्वा अस्मान् पीडयति इति अहम् आदितः एवं वदामि एकैकस्यापि अनुबन्धस्य इत्प्रत्ययवर्णस्य भिन्नं भिन्नं प्रयोजनमस्ति तद् स्वरनिमित्तं बहुशः स्वरनिमित्तम् अन्यथा गुणनिमित्तं गुणनिषेधनिमित्तम् इत्यादि इत्यादि आचार्यस्य एक टेक्निक् अस्ति एतत् तस्य शास्त्रविवरणस्य एक टेक्निक् अस्ति एतत् अस्तु तर्हि याज धातोः अपि सेम् एवमेवं भवति तत्र यज इत्यस्य स्थाने याज इति करोति याज यत्र कुत्वं भवितुमर्हति कुत्वं ण्यत् प्रत्ययः अस्ति कुत्वं भवितुमर्हति चेत् तस्य कुत्वस्य अनेन सूत्रेण निषेधः क्रियते तर्हि याच्यम् इति रूपं भवति भवन्तः कृत्वा पश्यन्तु अद्य भवतां होम्वर्क् अस्ति एतत् नेक्स्ट् अस्ति किमस्ति तत्र रुच इति धातु रुच इति धातु अस्ति रुच दीप्तावभिप्रीतौ च इति धातु अस्ति पश्यतु रुच धातु रुच दीप्तावभिप्रेतौ च इति टू शाइन टू ग्लो टू प्लीज टू लाइक टू एंजॉय एतेषु अर्थेषु रुच धातोः प्रयोगः भवति रोचते इति रूपं तत्र भुवादिगणे अस्ति आत्मनेपदी अस्ति अकर्मक धातु अस्ति सेट् अस्ति तत्र इयमिष्टगुणाय रोचताम् इति किरातार्जुनीयं लोट्लकारस्य प्रयोगः इयमिष्टगुणाय रोचताम् इति लोट्लकारः तत्र एकमेव अस्ति यथास्मै रोचते विश्वं तथेतं परिवर्तते इति भवन्तः जानन्ति साहित्ये एकम् अस्ति अपारे काव्यसंसारे कविरेव प्रचापति यथास्मै रोचते विश्वं तथेतं परिवर्तते इति अस्ति अस्तु नाम तत्र रुच धातोः किं भवति कथं भवति तत्र रोच्यम् इति भवति रोच्यम् इत्यत्र तत्र किं भवति तत्र चचोः खिण्यतोः इति ऋत्वं भवितुमर्हति अत्र किञ्चित् एवं विशेषः नाम तत्र पुगन्तलघुपथस्य इति गुणः तत्र रुच धातु ण्यत् प्रत्ययः या तत्र कुत्वं भवितुमर्हति परन्तु तस्य कुत्वस्य अनेन सूत्रेण निषेधः तेन कारणेन ऋत्वं तदेव भवति पुगन्तलघुपथस्य इति सूत्रेण तत्र किं भवति तत्र गुणः भवति चेत् किं भवति रोच इति भवति रोच या इति तत्र रोच्य इति प्रक्रिया भवति रोच्य इति रोचय रोच्य इति प्रातिपदिकं तस्मात् रोच्य इति प्रातिपदिकात् सुप्रत्ययः तदनन्तरं तत्र अमादेशः तदनन्तरं तत्र पूर्वरूप एकादेशे रोच्यम् इति रूपं भवति एवं भवति रूपं तत्र रोच्यम् इति रूपं भवति एवम् एतस्य प्रक्रिया भवति एतदेव अस्ति अग्रिमम् अस्ति
अग्रिममस्ति प्र उपसर्गपूर्वक वच धातु। प्र उपसर्गपूर्वक वच धातु। प्र इति उपसर्गः अस्ति, धातु अस्ति वच। वच धातु अस्ति, वच परिभाषणे इति धातु अस्ति। वच परिभाषणे इति धातु चुरादिगणे अस्ति, दशमगणे चुरादिगणे अस्ति। तत्र वाचयति इति विकल्पेन विकल्पेन निच् अस्ति, तत्र वैकल्पिक निच् अस्ति इति कृत्वा वाचयति इत्यपि रूपमस्ति, वचति इत्यपि रूपमस्ति। टु इन्फॉर्म, टु कम्युनिकेट, टु स्पीक, टु टेल, टु डिस्क्राइब इत्यादिषु अर्थेषु वच परिभाषणे इति अस्ति। वाचयति अथवा वचति इति उभयदापि भवति। उभयपदी अस्ति इति कृत्वा वाचयते। आत्मनेपदी तु निच् भवत्येव, तत्र निच् रहितं न भवति। तत्र निज अभावपक्षे परस्मैपदस्य प्रत्ययाः एव विधीयन्ते। अदृशाद्वा अनेन गणसूत्रेण अस्मात् धातोः निच् प्रत्ययः विकल्पेन भवति, अस्मात् विकल्पेन भवति इति अस्ति। अस्तु न, प्र उपसर्गपूर्वक वच धातु। प्र उपसर्गपूर्वक वच धातु अस्ति। एवमेव अस्ति, प्र उपसर्ग वच धातु तत्रापि एवं कुत्वं भवितुमर्हति। अनेन सूत्रेण निषेधः, अनेन सूत्रेण निषेधः। उपधावृद्धि प्रवाच य प्रवाच्य इति रूपं भवति। प्रवाच य प्रवाच्य। भवतां टिप्पणी पुस्तकं स्यात्, भवतां पुरतः टिप्पणी पुस्तके लिखित्वा स्थापयन्तु। प्रवच य प्रवाच य प्रवाच्य, सुप्रत्यये अमादेशे पूर्वरूपे प्रवाच्यम् इति रूपम्। प्रवाच्यं नाम ग्रन्थविशेषः इत्यर्थः। प्रवाच्यस्य अर्थः दत्तः अस्ति। प्रवाच्यो नाम ग्रन्थविशेषः इति अस्ति। प्रवाच्यं ग्रन्थविशेषः इति उक्तम्। ऋच धातोः अर्च्यम् इति, तत्र ऋच धातोः अर्च्यम् तत्र एवमस्ति। अत्र एकविषयेण सह एतत् पठनीयमस्ति। वस्तुतः ऋ इति तत्र ण्यत् भवति इति उक्तमस्ति, परन्तु तत्र एकः नियमः, ऋतुपथः यत्र भवति, ऋतुपथः यत्र भवति तस्मात् क्यप् अपि भवितुम् अर्हति। तत्र क्यप् अपि भवति। तर्हि अत्र ण्यविषयः नास्ति, मूलतः विषयः नास्ति। तर्हि परन्तु आचार्यः अस्मिन् सूत्रे ऋच धातोः अपि उल्लेखः आचार्यः कृतवान्, उल्लेखं कृतवान् अस्ति। यदि ऋच धातोः वस्तुतः क्यप् प्रत्ययः भवितुमर्हति, कारणं वयं तत् सूत्रं पठितवन्तः। किं सूत्रं पठितवन्तः? ऋतुपथाद् च अक्लृपि श्रुतेः इति सूत्रं वयं पठितवन्तः। यदा स्मरति खलु, यस्य ऋकारः उपधायाम् अस्ति तस्मात् क्यप् प्रत्ययः भवति इति। तर्हि क्यप् प्रत्ययः भवति इति भवति चेत् अत्र पुनः उल्लेखेन कः लाभः अस्ति? व्यर्थः अस्ति प्रयोगः। स्पष्टं न? यदा ऋतुपथ धातोः क्यप् प्रत्ययः आचार्येण विहितः, रैट्, तदेकत्र अस्ति। इदानीम् अस्मिन् सूत्रेपि आचार्यः ऋच धातोः प्रयोगं कृतवान् अस्ति। तर्हि ऋच धातोः ण्यत् प्रत्ययः नास्ति खलु, क्यप् अस्ति खलु। तर्हि आचार्यस्य प्रयोगः अत्र व्यर्थः। यदा व्यर्थम् आचार्यः न कथयति, कदापि आचार्यस्य प्रयोगः व्यर्थः न स्यात्। व्यर्थः भूत्वा तत् ज्ञापयति, तत् ज्ञापकं भवति किमस्ति? ऋच धातोः ण्यत् अपि भवति इति ज्ञापयति। ऋच धातोः क्यप् अपि भवति, ऋच धातोः किं भवति? ण्यत् अपि भवति। तदेव ऋतुपथत्वेपि अत एव ज्ञापकात् ण्यत्, अत एव ज्ञापकात् ण्यत्। अर्थात् अत्र ज्ञापकमस्ति। किं ज्ञापकम्? अस्मिन् सूत्रे ऋच धातोः प्रयोगः ज्ञापकमस्ति। किं ज्ञापयति? ऋच धातोः ऋतुपथः अस्ति चेत् क्यप् अपि भवति, तत्र ण्यत् अपि भवति। ऋच धातोः ण्यत् भवति इति ज्ञापकात् ण्यत् इति तत्र एवं ण्यत् भवति इति प्रमाणम् अस्ति। अन्यत्र सर्वत्र कदाचित् अन्यत्र सर्वत्र क्यप् भवेत्, ऋच धातोः ण्यत् भवति इति आचार्यः अत्र प्रमाणयति इति। इदानीं विषयः अवगतः स्यात्।
तत्र वयं धातुं पश्यामः कः धातुः अस्ति अस्माकं पुरतः इदानीं ऋ इति धातुः अस्ति ऋच ऋच धातुः अस्ति ऋ अनन्तरं च ऋच धातुः अस्ति ऋच धातु तत्र किमस्ति कस्मिन् अर्थे इति पश्यामः पश्यतु ऋच धातु स्तुतौ दीप्तौ च ऋच धातु स्तुतौ दीप्तौ च इति अस्ति धातु पश्यतु भवतां पुरतः दृश्यते ऋच धातु ऋचै ऋच स्तुतौ दीप्तौ च तुतादिगणे अस्ति टू प्राइज टू प्रे टू ग्लो टू शाइन इत्यादिषु अर्थेषु ऋच धातु ऋचति ऋचतः ऋचन्ति ऋचसि ऋचथः ऋचथ ऋचामि ऋचावः ऋचामः इति तस्य रूपं भवति तर्हि किमस्ति ऋच इति भवति चचोः कुभिण्यतोः इति सूत्रेण कुत्वं भवितुम् अर्हति तस्य कुत्वस्य अनेन सूत्रेण निषेधः क्रियते तदनन्तरं तत्र पुगन्तलघुपथस्य इति गुणः एकवारं पश्यामः कथमस्ति धातुः किमस्ति ऋच तत्र ऋ अनन्तरं च ऋच ऋच धातु ण्यत् प्रत्ययः तदनन्तरं पुनः तत्र किं भवति ऋच धातु तत्र कुत्वं न भवति ऋकारस्य स्थाने पुगन्तलघुपथस्य इति सूत्रेण तत्र किं भवति गुणः भवति पुगन्तलघुपथस्य इति लघुपथगुणः भवति लघुपथगुणः भवति चेत् ऋकारस्य गुणः भवति चेत् किं भवति अर् इति भवति अर् इति भवति तदनन्तरम् अत्र कः वर्णः अस्ति च इति अस्ति अनन्तरं या अस्ति तदनन्तरं संहिता संहितायां किं भवति अर्च्य इति भवति अर्च्य इति भवति संहिता अर्च्य इति प्रातिपदिकम् अर्च्य इति प्रातिपदिकात् पुनः सुप्रत्यये अमादेशे पूर्वरूपे अर्च्यम् इति रूपं सिद्धं भवति अस्तु तत्र अस्मिन् प्रकरणे त्यजेश्च इति एकं वार्तिकं त्यजेश्च इति एकं वाक्यमस्ति त्यजेः च इति तत्र वार्तिकमस्ति तत्र ण्यत् प्रत्यये परे त्यज धातोः अपि जकारस्य कुत्वं न स्यात् इति अस्ति वार्तिकार्थः त्यजेश्च त्यज धातोः अपि किं न भवति त्यज धातोः अपि किं ण्यत् प्रत्यये परे कुत्वं न भवति इति त्यजेश्च इति तेन त्याज्यम् इति अस्ति रूपं प्रति त्याज्यं त्यक्तुं योग्यम् इत्यर्थे त्याज्यम् इति शब्दः भवति ततः त्यज धातोः अपि समानम् एवम् अस्ति त्यज धातुः अस्ति त्यज तत्र दृश्यते भवतां पुरतः त्यज हानौ इति तत्र धातु त्यज इति त्यज हानौ इति भुवाति परस्मैपद धातु प्रसिद्ध धातु अस्ति त्यजति त्यजतः त्यजन्ति इति वयं रूपं जानीमः अत्रापि एवं त्यज इति त्यज हानौ इति अस्ति प्रक्रिया किमपि करणीयं नास्ति त्यज अनन्तरं या चजोः कुखिण्यत् प्रत्ययः चजोः कुखिण्यतोः इति तत्र कुत्वं भवितुम् अर्हति तस्य कुत्वस्य अनेन वार्तिकेन निषेधः भवति निषेधः भूत्वा तत्र किं भवति त्याज्यम् इति रूपं भवति त्याज्यम् काशिकायां पूज धातुः अपि तत्र अस्ति त्यजि पूज्योश्च इति काशिकायाम् अस्ति परन्तु अत्र अस्माकं पुरतः या काशिका अस्ति तत्र तु न दृश्यते तत् अत्र तु त्यजि तदा विवरणं न दृश्यते अहं दृष्टवान् अत्र न दृश्यते परन्तु अत्र कौमुदीकारः काशिकायाम् अस्ति इति काशिकाकारस्य उपरि आरोपयति परन्तु काशिकायां तु अत्र मम पुरतः काशिका अस्ति तत्र कुत्रापि काशिकायां तादृशम् एकं वाक्यं तु मया न दृष्टम् एनिवे तद् सिद्धान्तकौमुदीकारस्य मतमेतत् सः वदति त्यजि पूज्योश्च इति काशिका इति वदति परन्तु तदनन्तरं वदति तत्र पूजर्ग्रहणं चिन्त्यं तत्र पूज धातोः ग्रहणं चिन्त्यमस्ति किमर्थं भाष्य अनुक्तत्वात् इति भाष्ये तु ण्यत् प्रकरणे त्यजेः उपसंख्यानमिति हि भाष्यं भाष्ये किं वाक्यमस्ति
ण्यत्प्रकरणे त्यजेः उपसंख्यानम् इति अर्थात् त्यज धातोः उपसंख्यानं करणीयम् अर्थात् यत्र यज याच रुच प्रवच एतेन सह कस्यापि त्यज धातोः अपि उपसंख्यानं योजनं करणीयम् उपसंख्यानं करणीयम् इति भाष्यं तावदेव अस्ति तेन कारणेन पूज इति धातोः ग्रहणमस्ति तद् चिन्तनीयमस्ति तस्मिन् विषये आचार्यस्य तथा मतम् अस्ति इति सिद्धान्तकौमुदीकारस्य मतम् अस्ति इति यच यच याच रुच प्रवचर्चश्च इति सूत्रेण सह वयम् अद्यतनवर्गम् अत्र समापयामः वचो अशब्दसंज्ञायाम् इति अग्रिमसूत्रेण सह वयं श्वः आरम्भं कुर्मः शान्तिमन्त्रेण वर्गस्य समाप्तिं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति